ஸ்ரீ குருபியோனமாக அனைவருக்கும் நமஸ்காரம் இன்று அயோத்தி பாலராமர் பிரதிஷ்டை தினம் சுமார் ஐநூறு ஆண்டுகளுக்கு பிறகு மீண்டும் வருகிறான் நமது பாலராமன் தனது இருப்பிடம் தேடி ஓடோடி வருகிறான் அந்த ராமனை கொண்டாடி மகிழ்வோம் இந்த அற்புத தினத்திலே பாலராமன் வருகையை சொல்லும் திருப்புகழை இந்த தினத்தில் சொல்லி மேலும் சம்ஷேப ராமாயணமும் சேர்த்து பாராயணம் செய்து ராமனின் பேரருளை பெறுவோம் பாலராமனின் வருகையை சொல்லும் திருப்புகழ் எந்தை வருக ரகுநாயக்க வருக மைந்த வருக மகனே இனி வருக என்கண் வருக எனதாருயிர் வருக அபிராம இங்கு வருக அரசே வருக முளைஉண்க வருக மலர் சூடிட வருக என்று பரிவினோடு கோசலை புகழ வருமாயன் இது திருப்புகழில் பாலராமன் வருகையை போட்டிடும் பாடல் இந்த நன்னாளில் பாலராமனை வணங்கி இதை சொல்லி பாலராமனின் அருளால் வளமும் நலமும் பெறுவோம் அடுத்து சங்கேப ராமாயணம் சிறப்புகளை அறிந்து அதை இந்த நன்னாளில் பாராயணம் செய்யலாம் ஸ்ரீமத் வால்மீகி ராமாயணத்தின் முதல் சர்க்கம் சங்கேப ராமாயணம் அழைக்கப்பட்டது அதில் நாரத முனிவர் வால்மீகி மகரிஷிக்கு ராமர் கதையை சுருக்கமாக சொல்கிறார் பின்னர் ராமரின் வாழ்க்கையை பற்றி எழுதும்படி அவரை அறிவுறுத்துகிறார் ராமகதை புண்ணிய கதை இன்றும் பலர் தங்கள் வீடுகளில் தினமும் அல்லது வாரம் தோறும் இந்த சங்கேப ராமாயணத்தை படிக்கும் து நாம் படிப்பதோடு நம் குழந்தைகளுக்கும் சொல்வது மிகவும் இந்த சங்கேப ராமாயணம் மட்டும் படித்து எல்லா வரங்களையும் அடைந்தோர் பலர் நன்னாளில் அனைவரும் பாராயணம் செய்திருவோம் அஷ்ட ஐஸ்வர்யங்களையும் பெற்றிடுவோம் சங்கேப்ப ராமாயணம் சுமுக கபிலோ கர்ணக லம்போதரஷ விடக விக்னராஜோ விநாயக धूम्रकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः केरम्बस्कन्दपूर्वजः तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरम् नारदम् वाल्मीकिर्मुनिपुङ्गवम् कोऽण्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् द्युतिमान् कस्य बिभ्यति देवश्च जातरोषस्य संयुगे एतदिच्छाम्यकं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवंविधं नरं श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकीर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रकृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणा मुने वक्ष्याम्यकं बुद्ध्वा तैर्युक्तश्च श्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्कनक विपुलांसो महाबाकुकु कम्बुग्रीवो महाकनुकु महोरस्को महेश्वासो गूढशत्रुररिन्दमह आजानुबाकुस्सु शिराकासुललाटस्सु विक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते यशस्वी ज्ञानसम्पन्नः समाधिमान् प्रजापति सम श्रीमान् दाता रिपुनिषूदनक रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निश्चितः सर्वशास्त्रार्थतत्त्वज्ञो स्मृतिमान् प्रतिबाणवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनक स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव काम्भीर्ये धैर्येण किमवाणिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनकिसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्र ज्येष्ठम् श्रेष्ठगुणैर्युक्तम् प्रियम् दशरथः सुतम् प्रकृतीनाम् हितैर्युक्तम् प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत् प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्यातकैकै पूर्वम् दत्तवरा देवी वरमेन मया चत विवासनञ्च रामस्य भरतस्याभिषेचनम् सत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामास सुतम् रामम् दशरथप्रियम् स जगामवणं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेयः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्न सुमित्रानन्दवर्दनक भ्रातरम् दयितो भ्रातुः सौभ्रातरमनुदर्शयन् रामस्य दयिता भार्या नित्यम् प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमावधूः सीताप्यणुगता रामम् शशिनम् रोहिनीयता पौरैरणुगतो दूरम् पित्रा दशरथेन च श्रृङ्गिबेरपुरीसूतम् गङ्गाकुले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो रामः लक्ष्मणेन च सीतया तेवणेन वनम् गत्वा नदीस्तीर्त्वा बहुदकाः। चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसतं कृत्वा रममाण देव गन्धर्व सङ्काशास्तत्र ते न्यवसन् चित्रकूटम् गते रामे पुत्रशोकातुरस्तता। राजा दशरथ स्वर्गम् जगामविलपन् सुतम् मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमाणो राज्याय नैचद्राज्यम् महाबलः स वीरो रामपा गत्वा तु समात्मानम् रामम् सत्यपराक्रमम् अयाचद्भ्रातरम् रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामम् वचो ब्रवीत् रामोऽपि परमोदारक सुमहायशाः न चैचत्पितुरादेशाद् राज्यम् रामो महाबलः पादुके चास्य राज्याय न्यासम् दत्त्वा पुनः पुनः निवर्तयामा सततो भरतम् भरताग्रजः सकाममणवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्दोजितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रोद् दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विरादं राक्षसं हत्वा शरभङ्गम् ददर्शः सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरम् तथा अगस्त्यवचना चैव जग्राहैन्द्रम् शरासनम् खड्गम् च परमप्रीतस्तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वणि वणचरैः सह ऋषयोऽभ्यागमन् सर्वे वदा यासुरक्षसाम् स तेषाम् प्रतिशुश्राव राक्षसानाम् तथा वणि प्रतिज्ञातश्च रामेण वद संयति रक्षसाम् कृषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनि विरूपिता शूर्पणका राक्षसी कामरूपिणी तत शूर्पणकावाक्याद् उद्युक्तान् सर्वराक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसं निजगानरणे रामस्तेषाम् चैव पदानुगान् वने वनेतस्मिन्निवसता जनस्ताननिवासिनां रक्षसां निकतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवदं श्रुत्वा रावणः क्रोधमूर्छितः सखायं वरयामास मारीचं नाम राक्षसं वार्यमाणस्सु बकुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावणते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगामसखमारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जकार रामस्य गृद्रम् हत्वा जटायुषम् गृध्रं च दृष्ट्वा कृतां श्रुत्वा च मैथिलीं ततो विललापाकुलेन्द्रियक ततस्तेनैव शोकेन गृद्रं दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्दं रूपेण विकृतं घोरदर्शनं तं निखत्यमखाबाकुकु ददाख स्वर्गतश्च सख स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मणि पुनाम् अभिगचेति राघवं सोऽभ्यगच्छन्मखा तेजाका शबरीं शत्रुसूदनक शबर्या पूजितः सम्यग् ग्रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेण हनुमद्वचना चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलक आदितस्तद्यथावृत्तं सीतयाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकारसख्यं रामेण प्रीतश्च अग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रति रामाया वेदितम् सर्वं प्रणया दुःखितेन च च रामेण तदा वालिवधम् प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवशङ्कितश्चासीन् नित्यं वीर्येण राघवे राघवः प्रत्ययार्थं तु दुन्दुबेकायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निबम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णम् दशयोजनम् बिभेद च पुनः सप्तैकेन महेशुना गिरिम् रसातलं चैव जनयन् प्रत्ययम् तदा ततः प्रीतमनास्तेन विश्वस्तस्य महाकपिः किष्किन्दाम् रामसकितो जगाम च तदा ततो गर्जद्दरिवरः सुग्रीवो हेमपिङ्गळः नादेन महता निर्जगामहरीश्वरः अनुमान्य तदा तारां सुग्रीवेण समागतः निजगान च तत्रैनं शरेणैकेन राघवः ततः सुग्रीववचनाद् दत्त्वा वालिनमाघवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्तापयामास दिदृक्षुर्जनकात्मजाम् ततो गृद्रस्य वचनात् सम्पातेर्हनुमान् बलि शतयोजनविस्तीर्णं पुप्लुवे लवणार्नवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवणिकां गतां निवेदयित्वाभिज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षं च निष्पिष्य ग्रहणम् समुपागमत् ज्ञात्वा पैता मर्शयन्नाक्षसान् वीरो यन्त्रिणस्तान्यदृच्छया ततो दग्ध्वा पुरीं लङ्काम् ऋते सीताञ्च मैथिलीम् रामाय पुनरायान् महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणम् न्यवेदयदमेयात्मा दृष्टा सीतेति तत्त्वतः ततः सुग्रीवसकितो गत्वा तीरम् महोददेः समुद्रम् क्षोभयामास क्षरैरादित्यसन्निभैः दर्शयामास चात्मानम् समुद्रसरिताम् पतिः समुद्रवचनाच्चैव नलम् सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामसीतामनुप्राप्य परां व्रीडामुपागमत् तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्ज्वलनं सती ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभो रामः सम्प्रकृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरम् सदेवर्षिगणं तुष्टं राघवस्य महात्मनः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोद देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन सुहृद्वृतः भरद्वाजाश्रमम् गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकम् रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितश्च सख पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा सहितो नगः रामसीतामन् राज्यम् राज्यं पुनर्वाप्तवान् प्रहृष्टमुदितो लोकस्तुष्टपुष्ट सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं किञ्चिद् द्रक्ष्यन्ति पुरुषा क्वचित् नार्यश्चाविदवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं वयं किञ्चिन्ना सुमज्जन्ति जन्तवः न वातजम्बयं किञ्चिन्नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवां कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यम् च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति इदं पवित्रं पापग्नं पुण्यं वेदैश्च सम्मितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः स पुत्रपौत्रः स गणः प्रेत्य महीयते पटन् द्विजो वा कृशभद्वमीयात् स्या क्षत्रियो शूद्रोऽपि महत्त्वमीयात् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे श्रीरामायणकथासंक्षेपरामायणं सम्पूर्णम् श्रीगुरुभ्यो नमः हरिः ओम्